पर्णवीदीयति अभिद्रोणान्यासनम् एकदेवो विपाकृतो जिह्वराम् सिधावति पपमानो अदाभ्यः एकदेवोऽपि पन्युभिः पपमानरताजुभिः हरिर्वाजाय मृज्यते एष विश्वानिवाज्यासूरो यन्निवसत्त्वभिः अपमानस्युषा सति एष देवो राचर्यति पपमानो दशस्यति आविष्क्रेणोदिवग्मनम् एष विप्रैरभिष्टुतोपो देवो विगाहते तथद्वत्नानि दाशुषे एष दिवम् विधावति चिरोदराम् सिधारया अपमानः कणिकृते एष दिवम् व्यासरत्तिरोरजाम् स्मृतः अपमानस्वध्वरः येन प्रत्नेन जन्मना देवो देवेभ्यः हरिः पवित्रे अर्हति येन वचनपूर्वम् रतो जज्ञानो जनजन्निषाः धारया भवते सुतः सनाजसो मजेषी च पवमानमहिश्रवाः अथा नो वस्य सकृतिः सनाज्योतिस्तना स्वा अर्विश्वाजरो मरोहरा अथा नो वस्य सकृति सनादक्ष मुदक्रधुमसोमृधोजिः अथा नो वस्य सकृति अवीरारः पुनीरसोमीन्द्राय पातवे अथा नो वस्य सकृति ेनाभजत वक्रत्वातभोतिभिः अथा नोमस्य सस्कृति तवक्रत्वातभोतिभिर्दोक्मस्य वसूर्यम् अथा नोमस्य सस्कृति अभ्यर्णस्वायुधसोमद्विपर्हसं रजम् अथा नोमस्य सस्कृति अभ्यार्णानवच्युतोदयम् समत्सुदासैः अथा नोमस्य सस्कृति त्वाम् यज्ञैरविवृधन् पवमानविधर्मणि अथा नोमस्य सस्कृति दयन्नश्चत्रमश्विनमिन्दो विश्वायुमाभर अथा नोमस्य सस्कृति समिद्धो विराजति व्रीडन् मृढाकनिक्रदत् तनो न पात्पवमानशृङ्गेसि सा नो अर्षति अन्तरिक्षेण रारजत् ईलेन्नः पवमानो रयिर्विराजत् द्युमान् मधोर्धाराभिरोजसा हरिः प्राचीनमोजसा पवमानस्तृणम् हरिः देवेषु देवैयते उदादैर्जिहते बृहद्वारो देवैर्हिरण्यैः अपमाने रसुष्टुताः सुशिल्पे बृहति मही पवमानो वृषण्यति नोषासानदर्शते उहादेवानृतक्षसाभोता रादेव्याहुवे पवमानमिन्द्रो वृषा भागती पवमानस्वरस्वदेवा मही इमन्ना यज्ञमागमन्तिस्रो देवीः सुपे ससः स्पष्टारमग्रजाम् गोपाम् पुरो यावा नमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिम् पवमानवद्भासमम् दिशारया सहस्रवल्सम् हरि सम्भ्राजमानम् हिरण्ययम् विश्वे देवा स्वाहा कृतिम् पवमानस्यागत वायुर्बृहस्पतिस्वोर्जोऽग्निरिन्द्रः सजोषसः मन्द्रया सोमधारजा वृषा भवस्वदेवयोः अव्योमारेष्वस्मयोः
अभिद्यम् मध्यम् मदमिन्द्रमिन्द्रजितिक्षरा अभिवाजिनो अर्वतः अभिद्यम् भूर्यम् मदम् सुभानो अर्षपवित्रा अभिवादमुतस्रवाः अनर्गत्रादयिन्द्रभावो न प्रपदासरन् पुनाना इन्द्रमासत यमत्यमिव वाजिनम् व्रजन्ति योष नो दश मये क्रीडम् तमत्याविम् तम् गोभिर्वृषणम् प्रसम्मदाय देववीतये श्रुतम्भराय संसृज देवो देवाय धारयेन्द्राय पवते सुतः अयो यदस्य दीपयत् आत्मा यज्ञस्य रम् ्याणः पावते सुतः रत्नम् निवादिकाव्यम् देवापूरामयिन्द्रयुर्मदम् वदिष्ठभीतये गुहासिद्धशिषे गिराः असृग्रमिन्दवः पथा धर्मम् मृतस्य सुश्रियाः इदाना अस्य योजनम् तथा रामध्वो अग्रियो महीरपो विगाहते हविर्हविष्वन्द्याः प्रयुजो वाचो अग्रियो वृषावचक्रदध्वने सद्वाभिसद्यो अध्वरः अर्यत्काव्या कविर्नृम्णावसानो अर्षति स्वर्वाजीशीषासति अपमानो अभिस्पृधो विशो राजेव सीदति यदि वृण्वन्ति वेधसाः अव्यो बाले परिप्रियो हरिर्वनेषु सीदति रेभो वानुष्यते मती सवाजमिन्द्रमश्विना साकम् मतेन गच्छति रणायो अस्य धर्मभिः आमित्रावरु नाभगम् मद्भः पवन्तभूर्मजाः इदाना अस्य सक्मभिः अस्मभ्यम् रोदसीरयम् मध्वो वाजस्य सातये स्रवो वसूरिसञ्जीतम् एते सोमाः अभिप्रियमिन्द्रस्य काममक्षरम् अर्धम् अस्य वीर्यम् नानासश्च मोदो गच्छन्तो वाजुमश्विना तेनोधान्तु सुवीर्यम् इन्द्रश्च सोमराधसे पुनानो हार्दि चोदय ऋतस्य योनिवासनम् मृजन्ति द्वादशक्षिपो हिन्वन्ति सप्तधीतजाः अनुविप्रा अमादिषुः देवेभ्यस्त्वामदायकम् सृजानमति मेष्याः सङ्गोभिर्वासयामसि गुणानः कलशेष्वावस्त्राण्यऋषो हरिः परिगव्यान्यव्यत मघो न आपवस्वनो जहि विश्वापद्विषाः इन्दो सखायमावीश वृष्टिम् दिवः परिस्रवद्युम्नम् पृथिव्या अधि सो न सोमपृत्सुधाः त्रिचक्षसम् त्वा वयमिन्द्रवीरम् स्वर्विदम् भक्षेमहि प्रजामिषम् परिप्रिया दिवः कविर्वजांसि नप्योऽर्हितः सुपानो याधिकविक्रतुः प्रक्षयाय पन्यसेदनाय जुष्टोः अद्रुहेः नित्यर्षजनिष्ठया स सोनर्मातरासु चर्जातो जाते अरोचयत् महान् महीर्तावृथा स सप्तधीतिभिर्हितो नद्यो अजिन्वदद्रुहाः जाये गमक्षीवा मृदुः अभिसन्तमस्त्रेतम् महेयुवा न मादधुः इन्दोमिन्द्रतव व्रते अभिवन्निरमत्यः सप्तपस्य दिवावहिः त्रिविर्देवैरतर्पयत् अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनानजङ्घनः
नूनम् यसेन वीयसे सूक्ता यसा जया पदः रत्नवद्रो जया रुजाः पपमानमहिश्रभो कामश्वम् राशि वीरवत् सना मेधां सना स्वाहा स्वारसोरसायुवार्वन्तो नस्रवस्य वाः सोमासो राजय अक्रमः इन्द्रासोरसायिवदधन् विदेकभस्योः भरासकारिणामिव राजा नो न प्रशस्तभिः सोमासो गोभिरञ्जते यज्ञो न सप्तधातृभिः परीषु बाणास इन्द भोमदाय बर्हणा गिरा सुता अर्षन्ति धारया आपानासो विवस्वतो जनन्तभुषसो भरम् सूराह्नम् वितन्वते अपद्वारा मदीनाम् प्रत्नारिण्वन्ति कारवाः कृष्णो हरस आजवाः समीचीना स आसते होतारः सप्तकामयः पदमेकस्य बिभ्रतः नाभानाभिन्न आददे चक्षुश्चित्सूर्ये सजा हरेरपद्यमादूहे अभिप्रिया दिवस्पदमध्वर्युभिर्गुहाहितम् सूरः पश्यति चक्षसा ीगायतानरः पवमानायेन्द्रवे अभिदेवाङ्गियक्षते अभिदेवधूनावयो सर्वानो अशिश्रयुः देवम् देवाय देवयु स नः पवस्वसङ्गभे सञ्जनाय समर्वते सम्राजन्नोषधीभ्यः भ्रवेणुस्वत वसे ऋणाय दिविस्पृशे सोमाय घातमर्चत हस्तच्युतेभिरद्रिभिः सुतम् सोमम् पुनीतन मधावाधावता मधु नमसेदुपसीदत दध्येदभिश्रीनीतन इन्दुमिन्द्रे दधातन अमित्रः वितर्षणिः पवस्व सोमसङ्गवे देवेभ्यो अनुकामकृत् इन्द्राय सोमपात वेमदाय परीषिच्यसे मनश्चिन्मनसस्पतिः अवमानसुवीर्यम् रयम् सोमपरिणीहिनः इन्दविन्द्रेण नो युजा सोमा अर्ग्रमिन्दवः सुतारितस्य साधने इन्द्राय मधूमत्तमाः अभिविप्रा अनूषदगावो वत्सम् न मातरः इन्द्रम् सोमस्य पीतये मदच्चुक्षे दिसाधने सिन्धोरूर्माभिपश्चित् सोमो गौरी अधिश्रुतः दिवो नाभाविचक्षणो यो भारे महीयते सोमो यः सुक्रतुः कविः यः सोमः कलशेष्वान्तः पवित्र आहीतः तमिन्दुः परीषस्वजे प्रवाचमिन्दुरिष्यति समुद्रस्याधिविष्टपि जिह्नन् कोशम् मधुस्तुतम् नित्यस्तोत्रो वनस्पतिर्धीनामन्दस्य वर्दुघाः इन्वानो वानुषा युगा अभिप्रिया दिवस्पदा सोमो हिन्वानो अर्हति विप्रस्य धारया कविः आपवमानधारय रजम् सहस्रवर्चसम् अस्मे इन्दो स्वाभुवम् भद्रम् वो अभिवादयमनाः ओ हरिः ओ सोमः पुनानो अर्षति सहस्रधारो अत्यभिः वायोरिन्द्रस्य निष्कृतम् अपमानवस्य गोविप्रमभिप्रगायत
सुष्वानम् देववीतये अपमम् देवाजसातये सोमास्रहस्रपाजसः नृणाना देववीतये उत नो वाजसातये पवस्व बृहतीरिषाः युमदिन्दो सुवीर्यम् तेन सहस्रणम् भजम् पवन्तामा सुवीर्यम् सुवाना देवा स इन्दवः अत्या हि यानानहेद्रभिरसृग्नम् वाजसातये विवारमव्यमासवाः वास्रार्षन्दीन्दवोभिवत्सम् न धेनवः धन्विरेकभस्योः दुष्ट इन्दाय मत्सरः पवमानकनिक्रदत् विश्वा अभद्विषो जहि अभघ्नन्तो अराम्नः पवमानाः स्वदृशाः यो नामृतस्य सीदत परिप्राशिष्टदकविः सिन्धोरूर्मावधिसृजः कारम् बिभ्रत्पुरुस्पृहम् निराजधीसबन्धवः पञ्चव्राता अपश्यवाः परिष्कृण्वन्ति धर्मसिम् आदस्य सुष्मिनो रसे विश्वे देवा वत्सत यदि गोभिर्वसायते निर्विनानो विधावधिजहच्छर्याणि तान् वा अत्रा सञ्जिघ्नते युजा नप्ते धर्यो विवस्वतः शुभ्रो नमा मृजे युवा गाः कृन्वानो न निर्निजम् अधिश्रुतीरश्चता गव्याजि गात्यन्या पर्यमीयद्धियम् विदे अभिक्षिपः समग्मदमर्जयन्ति ऋषस्पतिम् पृष्ठाजभ्रतपाजिनाः परिदिव्यानि मर्मे सद्विश्वानि सोमपार्थी वा वसूर्याज्ञस्मयोः देशधिया जात्यन्यासूरो रथेभिरासुभिः गच्छन्निन्द्रस्य निष्कृतम् येष पुरुधीयाजते बृहते देवतादये यत्रामृतासते एष हितो विनीयते तशुभ्रवतापथा यदि तुञ्जन्ति भूर्णयः एष शृङ्गारिगोधो वच्छसीदे योच्यो ओ वृषा नृणाधारवोजसा एष रुक्मभिरीयते वाजी शुभ्रेभिरंसुभिः पतिस्सिन्धू नाम् भवन् एष पशूनिवृद्धनापरुषाय इमाहति अवसादेषु गच्छति एतम् रेजन्ति मध्यमुपद्रोणेष्वाजवाः न चक्राणम् बहीरिषाः एतमुच्यन्तसक्षिपो भृजन्ति सप्तधीतजाः स्वायुधम् वलिन्दमम् रते सोतारभोर्ण्यो ओरसंवदा जघृष्वाजे सर्गो न तत्येतसः कृत्वा दक्षस्य रथ्यमपोपसा नमन्दसा घोरामन्वेषु सश्चिव अनप्तभत्सु दुष्टरम् सोमम् पवित्रासृज मुनीहीन्द्राय पातवे प्रभो नानस्य चेतसा सोमः पवित्रे अर्षति कृत्वा सहस्तमासदत् कृत्वा नमोऽभिरिन्द्रभगीन्द्रसोमा अगृक्षत महे भराय कारिणाः पुनानो रूपे अव्यजे विश्वा अर्डम् अभिस्विजाः सूरो न घोषो तिष्ठति दिवो न सानो विप्युषीधाराः सुतस्य वेधसाः पवित्रे अर्षति त्वम् सोममिवस्ति दम्पना पुनान आयुषु
कव्यो वारम् विधावसि प्रणिम्नेने वसिन्धवो ग्रन्थो वृत्रानि भूर्णायः सोमा अदृग्रमासवाः अभिसो वानास इन्द्रवो वृष्टय पृथिवीमेव इन्द्रम् सोमासो अक्षरन् अर्त्योर्निर्मत्सरोमदः सोमः पवित्रे अर्षति यज्ञम् रक्षाम् द्विजे भयोः आकलशेर्धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु बद्धते अदित्री सोमरोचनारोहन्न भ्राजसे दिवम् यज्ञान् सोजन्नचोदयः अनोषत भूर्धन् यज्ञस्य कारवाः तथा नाश्चक्षसि प्रियम् अमत्वा वाजिरन्नरो जीभिर्विक्राः अवश्यवाः ऋजन्ति देवतादये मधोर्धा रामनुक्षरतीव्रः सधस्तमासदः चारर्मिलाय वीतये परीषु बाणो गिरिष्ठाः पवित्रे सोमो अक्षाः मरेषु सर्वधासि त्वम् विप्रस्त्वम् कविर्मधु प्रजातमन्धसः मदेषु सर्वधासि तव विश्वे सचोषसो देवासः प्रीतिमासद मदेषु सर्वधासि आयो विश्वानिवार्यापसूनिहस्तयोर्दधे मदेषु सर्वधासि यजि मे रोदसि महीसं मातरे भदोहते मदेषु सर्वधासि हरियो रोदसि उभे सद्यो वाजेभिरर्षति मदेषु सर्वधासि सजुष्मीकलशेष्वा पुनानो अचिक्रदत् मदेषु सर्वधासि यत्सोपचित्रमुख्यम् दिव्यम् पार्थिवम् वसु तन्नः पुनान आभर इवम् ह्यस्तस्वर्पति इन्द्रश्च सोभगोपति ईशानाविप्यतम् धियाः वृषा पुनान आयुषस्तनजन्नधिबर्हिषि हरेशान्यो निवासदत् अपावसन्दधीतयो वृषभस्याधिरेतसि सूनार्भत्सस्य मातराः उगद्रेषण्यम् देव्यः पुनालो गर्भमादधत् याः शुक्रम् दुहते पजाः उपशिक्षापतस्तुषोऽभिजसमाधेहि शत्रुषु अपमानविदारयम् निशत्रोस्वमवृष्ट्यम् निषुष्पम् निवयस्थिर दूरे वा सतो अन्धीवा प्रकविर्देववीतये व्योवारेभिरर्षति साह्वान् विश्वा अभिस्पृधाः जरद्रभ्यावाजम् गोमन्दमिन्वति अपरमानः सहस्रणम् परिविश्वानि चेतसा वृषसे पपसे मती सरः सोमस्रवो विदः अभ्यर्ष बृहद्यसो भगवद्यो ध्रुवम् रयम् इषम् स्तोत्रभ्याभर त्वम् राजेव सुव्रतो किल सोमावीवेशिष पुरानो वह्ने अद्भुत समन्नीरप्तु दुष्टरो भृज्यमानो गभस्त्योः सोमश्चमूषु सीदति क्रेलर्मघो नमम् भजः पवित्रम् सोमगच्छसि तथस्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्राय कृष्णायः मत्सराजः सर्विदाः गृह्णन्तो अभियुजः सुष्पये वरिभोविदाः स्वयम् स्तोत्रे वायस्कृताः न
ृषाक्रेलन्दैन्दवस्वधस्त मध्ये गमित् सिन्धोरुणाभ्यक्षरन् एते विश्वा निवार्यापवमाना स आसत निदान सप्त योगसे आस्मिन् विसङ्गमिन्दबोधधातावेन मादिशे यो अस्मभ्यमरा वा गवर्नरध्यान्नबन्धधाता केतमादिशे शुक्राः पवद्भवर्णसा एतभुत्ये अभिमसन्काष्टाम्बाजिनो अक्रत सतः प्रासा विषर्मतिम् एते सोमास आस बोधसा इव प्रभाजिनः सर्गा सृष्टा हेषत एते माता जिवोरवः पर्जन्यस्येव वृष्टयाः अग्नेरेव भ्रमावृथा एते भूताभिपश्चितः सोमासोदध्या शिरः विभाव्यानसुर्धियाः एते मृष्टा अमर्त्याश्रिवांसोरसस्रमः इयक्षन्दः पथो रजाः एते भ्रष्टा निरोदसोर्वे प्रयन्तोऽव्यानशुः उदेतमुत्तमम् रजाः तन्तुम् तन्वानमुत्तममनुप्रवत आसत उदेतमुत्तमायम् त्वम् सोममणिभ्यावसुगव्याविधारयः कथम् तन्तुमधिक्रतः सोमा अदृग्रमासभोमधोर्मधस्य धारया अभिविश्वानिकाव्या अनुप्रत्नास आजवः पदन्नवीयो अक्रमुः सुचेजानन्दसूर्यम् आपवमाननोभरार्यो अदासुशोकयम् कृधि प्रजापतीरिषाः अभिसोमास आजवः पवन्ते मध्यम् मधुरम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति धर्मसिद्धधान इन्द्रियम् वशम् सुवीरो अभिसस्तिमाः इन्द्राय सोमपवसे देवेभ्यः स धमाद्याः इन्द्रो वाजम् सृषासि अस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघनजघनच्चनो रसोमासो अधन्विषः पवमाना स इन्द्रवः श्रीनानाक्षुमृञ्जत अभिकावो अधन्विषरापो न प्रपता यतीः पुराणा इन्द्रमासत प्रपवमानधन्वसि सोमेन्द्राय मातवे त्रिभिर्यतो विनीयसे त्वम् सोमनृमादनः पवस्वचर्षणी सहे तस्निर्यो अनुमात्याः इन्दो यदद्रिभिः सुतः पवित्रम् परिधावसि अरमिन्द्रस्य धाम्ये पवस्वरित्रहन्तमोक्षेभिरनुमाज्राः श्रुतिः पावको अद्भूतः श्रुतिः पावकमुच्यते सोमस्तुतस्य मध्वाः देवावीरघनम् सः पवस्वलक्षसाधनो देवेभ्यः पीतये हरे मरुद्भ्यो वायवे मदाः पवमानधियाहितो ओभियोनिम् कनिक्रदत् धर्माणा वायुमावीश सम् देवैः सोमते वृषा कविर्यो नावधिप्रियः वृत्रः देववीतमः विश्वारूपाण्या विसन्पूनानो यादिहर्यतः यत्रामृता स आसते अरुणजनयङ्गिरस्तोमः पवत आजुषग् इन्द्रम् गच्छन् कविक्रतुः आपवस्वमतिन्दव पवित्रम् धाराजाकवे अर्कस्य योनिमासनम्
समृक्षन्तपाजिनामुपस्थे अधीतेरधि विप्रासो अन्याधिया तङ्गावो अभ्यनूरदसहस्रधारमक्षीतम् इन्दुम् धत्तारमादिवः तम् मेधाम् मेधयाख्यन्पवमानमधिद्यवि धर्मसिम् भूरिधायसम् तमह्यन् भुरुजोऽर्धिया सम्वसानम् विवस्वतः पतिम् वाचो अदाभ्यम् त्वम् सानावधीजामजोहरिम् हिन्वन्त्यद्रिभिः पर्यतम् भूरि चक्षसम् तम् वा हिन्वन्ति वेदसः पवमानगिरावृधम् इन्दमिन्द्राय मत्सरम् एषकविरभिष्टूतः पवित्रे अधीतोऽसते पुराणोऽघ्नन्नपसृधाः एष इन्द्राय वायवे स्वर्ग्यत्परिषिच्यते पवित्रे दक्षसाधनः एष नृभिर्विनीयते दिवो मूर्धा मृषा सुतः सोमो वनेषु विश्वविद् एष गव्युरचिक्रदत्पवमानो हिरण्ययोः इन्दः सत्राजिनस्कृतः एष सूर्येणहासते पवमानो अधिद्यपि पवित्रे मत्सरो मदाः एष सृष्ट्यधिष्यदन्तरिक्षे वृषा हरिः पुनान इन्दुरिन्द्रमा एष वाजीहितो नृभिर्विश्वमिन्मनसस्पतिः अव्योवारम् विधाति एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विश्वाधामान्याविशन् एष देवः सुभाजते धियो नाममर्त्यः वृत्रः देववीतमः एष वृषा कणिक्रदग्रसभिर्जामिभिर्यतः अभिद्रोणायुधावति एष सूर्यमरोचयत्पवमानो विचर्षणिः विश्वाधामानि विश्ववित् एष सुष्मदाभ्यः सोमः पुनानो अर्षति देवावीरघसं सः प्रास्य धारा अक्षरम् वृष्टः सुतस्यौजसा देवाभूषतः सत्यम् वृजन्ति वेधसो गृणन्तः कारवो गिला ज्योतिर्जज्ञानमुख्यम् सुषः सोमतानि ते पुनानाय प्रभूवसो अर्धासमुद्रमुख्यम् विश्वावसूरिसञ्जयन्वस्वसो मधारया द्विषद्वेषांसि सध्यग् रक्षासु नो अरर्षस्वनात्समस्य कस्यचित् निजो यत्र मुमुच्महे येन्दोपार्थिवम् रयिम् दिव्यम् पवस्वधारया युमन्ताम् सूक्ष्ममाभर धारा अस्य सुष्मिनोऽथा पवित्रे अक्षरन् पुनानो वाच विश्वति इन्दर्हि यानः सोतृभिर्मृज्यमानः कनिक्रदत् इयत्ति भग्निमिन्द्रियम् आनः सुष्मम् दृशाख्यम् वीरवन्तम् पुरःस्पृहम् भवस्वसो मधारजा सोमो अतिधारयापवमानो अशिष्यदत् अभिद्रोणान्यासदम् अप्सत्तामधूमत्तमम् हरिम् हिन्वन्त्यद्रिभिः इन्दमिन्द्राय पीतये सुनोतामधूमत्तमम् सोममिन्द्राय भद्रिणे चारुम् श्रद्धाय मत्सहम् स्वाध्यापवमानासो अक्रमुः ऋजिम् कृण्वन्ति चेतनम् दिवस्पृथिव्याधिभवेन्दोद्युम् न वर्धनः भवाजानाम् पतिः तुभ्यम् वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः
आप्यायस्व समे दुते विश्वतस्वमवृष्ट्यम् भवाजस्त सङ्गजे तुभ्यम् गावो घृतम् वयो बभ्रो दुदुःख्रे अक्षीतम् पर्षक्षे अधिसानवि स्वायुधस्य ते सतो भुवानस्य पते भयम् इन्दो सखित्तमुष्मसि रसो मा सोमदच्युतस्रवासे नो मघोराः सुता विदधे अक्रमुः आदीन्द्रदस्य योष नो हरिम् हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय भीतये आदीम् हंसो यथा गणम् विश्वस्यावीव सन्मतिम् अत्यो न गोभिरज्यते उभे सोमाचाकाशम् मृगो न दत्तो अर्षसि सीदम् ऋतस्य यो निमा अभिगावो अनूषतयोषा जारमीव प्रियम् अगन्नाजिम् यथा हितम् अस्मे देहिद्युमद्यसो भगवद्भ्यश्च मह्यम् च सनिम् मेधामुतस्रवाः रसो मासोऽपि कश्चिगोपान्नयन्त्योर्मयाः मनानि महिषा जीव अभिद्रोणानि बभ्रवः शुक्रारुतस्य धाराया वाजम् गोमन्दमक्षरन् सुता इन्द्राय वाजवेवरुणाय मरुद्भ्याः सोमा अर्षन्ति विष्णवे इस्रो वाच उदीरते गावो विमन्ति धेनवाः हरिरेति कलिक्रदति अभिब्रह्मीरनुषदजग्मीर्हृदस्य मातराः मन्वज्यन्ते दिवशिशुम् राजस्य मुद्रां चतुरोऽस्मभ्यम् सोम विश्वताः आपवस्वदहस्रिणाः प्रसो बाणो धारा जातनेन्दर्हिन् बाणो अर्षति ऋजदृढाव्योजसा सुत इन्द्राय वाजवे वरुणाय मरुध्याः सोमो अर्षति विष्णवे वृषाणम् वृषाभिर्यतम् सम्बन्धि सोभमद्रीभिः दुहन्ति षट्मनापजाः भुवत्कृतस्तमर्जो भुवनिन्द्राय मत्सरः संरोमैरज्यते हरिः अभिमृतस्य विष्टपम् दुहते वृष्णी मातरः चारुप्रियतामम् हरिः समे नमकृता इमा गिरो अर्षन्ति सश्रुताः धेनोर्वाश्रो अविवसत् आनः पवस्वधारयापवमानरजम् पृथम् दया ज्योतिर्विदासीनः इन्दो समुद्रमीक्षय पवस्व विश्वमेजय राजो धर्ता नवोजसा त्वया वीरेण वीरमोभिश्रावृतम् यतः क्षरारो अभिवार्यम् प्रवाजमिन्दोरिष्टदिशिषा सन्वाजसा ऋषीः प्रतावेदान आयुधा तङ्गेर्भिर्वाजमेङ्खयम् पूनानम् वासयामसि सोमञ्जनस्य गोपतिम् विश्वो यस्य भ्रतेजनो दाधारधर्मनस्पतेः पुनानस्य प्रभुवासोः असर्जिरथ्यो यथा पवित्रे सम्भोः सुतः काष्मन्वादीन्यक्रमीत् समह्नः स्वमजाग्रेभ्यः पवस्वदे भवीरति अभिकोशम् मधुस्तुतम् स नो ज्योतिम् त्रिपूर्यपवमानविरोचय रत्ने दक्षायनो हि नु शुम्भमानरितायुभिर्भज्यमानो गभस्त्योः पपदेवारे अव्यये स विश्वादासुषेव सुसोमो दिव्यानि पार्थिव पपतामान्तरिक्ष्या आदिवस्पृष्टमस्वयुर्गव्ययुः सोमरोहसि वीरजुः स वसस्पते
सदतः पीतये वृषा सोमः पवित्रे अर्हति विघ्नम् रक्षांसि देवयोः स पवित्रे विलक्षणो हरिरर्हति धन्वसिः अभियो निङ्कलिक्रदत् स बाजीरोचनादिवः पवमानो विधावति रक्षोहावारमव्ययम् स कृतस्याधिसानाभिपवमानो अरोचयत् यामिभिः सूर्यम् सः सवृत्रः मृढा सुतो वारिवो विददाभ्यः सोमो वाजामि वासरत् स देवः कविनेषितो ओभिद्रोणानि धावति इन्दुरिन्द्राय मङ्घना एषभुश्च वृडारथो व्योवारेभिरर्हति गच्छन्वाजम् सहस्रणम् एतम् धृतस्य जोष नो हरिम् यन्पञ्चद्रिभिः इन्दुमिन्द्राय पीतये एतम् यम् हरितो दशमर्भ्यजन्ते अपश्युपाः याभिर्मदाय शुम्भते एकस्य मानुषीष्वासेनो न भिक्षुषीदति गच्छन् जारो न योषितम् एकस्य मज्जोरसोपचष्टे दिवःशिशुः ययम् दुर्वारमावीशत् एकस्य पीतये सुतो हरिरर्षति धन्वसिः क्रन्दन्योनिमभिप्रियम् आसुरर्षन्मते परिप्रियेण धाम्ना यत्र देवादिति ब्रवन् परिष्कृण्वन्निष्कृतम् जनाय जातजन्निषाः वृष्टिम् दिवः परिस्रव सुतयेति पवित्र आद्विषिन्दधा नवोजसा विचक्षा नो विरोचयन् अयम् सयो दिवस्परिरभुजामा पवित्रः सिन्धोरूर्माव्यक्षरत् आविवासन्वरावतो अथो अर्वावतः श्रुतः इन्द्राय शिच्यते मधु समीचीनालोषदः हरिम् यन्वञ्चद्रिभिः यो नावृतस्यासीदत पुनानो अक्रमीदभिविश्वाविधो वितर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोनिमरुणोरोहद्गमलिन्द्रम् मृषा सुतः ध्रुवे सदासि सीदसि नूनो रयम् महामिन्दोऽस्मभ्यम् सोमविश्वदाः आपवस्वसहस्रणम् विश्वा सोमपवमानद्युम्नानीन्दवाभर विदासहस्रिणीरुषाः स नः पुनान आभररयम् स्तोत्रे सुवीर्यम् जरितुर्वर्धजागिराः पुनानयन्दवाभर सोमद्विवर्हसं रयम् वृणन्निन्दोनमुख्यम् प्रजेरावो न भूर्नायस्वेरा अयासो अक्रमः ग्रन्थः कृष्णामपत्पथम् सुविदस्य मनामहे दिशेतुम् दुराव्यम् साह्वाम् सोदस्योमम् व्रतम् शृण्वे विष्टेरेव स्वनः पवमानस्य सुष्मिनाः चरलम् दिविद्विजो दिवि आरस्व महीमिषङ्गो वारिन्दो हिरण्यवत् अश्वावद्वाजावत्सुतः सपारस्वहिरर्षणः महीरोदसीवृण उषासूर्यो न रश्मिभिः परीरस्य महिरण्याधाराया सोमभिस्वदाः सदा रसेवभिष्टवम् जनयन् रोचनादिवो जनयन् नप्सु सूर्यम् वसानोगा अपोहरिः देवप्रत्नेन मन्माना देवो देवेभ्यस्परि धारया पुरते सुतः मालधारायूर्वदेवम् देवाय साधये सोमासहस्रपादसः दुगानप्रत्नमित्तयः परिष्णे परिषिच्यते
क्रन्दन् देवाङ्गजीगरत् अभिविश्वानिवार्याभिदेवाङ्गृता वृधाः सोमः पुनानो अर्षति गोमन्नः सोमवीरवदस्वा भद्वाजवत्सुतः पवस्रविहतीराः यो अद्य इव मृज्यते गोभिर्मदायतः तङ्गेभिर्वासयामसि चन्द्रो विश्वामस्युभोगिरशृम्भन्ति पूर्वसा इन्दुमिन्द्राय पीतले पुनालो यादिहर्यतः सोमो गेर्भिः परिष्कृतः विप्रस्य मेध्यादिधेः अपमानविदायमस्मभ्यम् सोमसुश्रियम् इन्दो सहस्रभद्रथम् इन्दुरज्योरवाजसृक्कणिक्रन्ति पवित्रा यदक्षारदीदेवयोः अपस्वाजसादये विप्रस्य गृणतो वृधे सोमरास्वसुवीर्यम् भद्रम् नो अभिवादयमनाः